इस्राएल पैलेस्टाइन देशयोः जायमानः संघर्षः तीव्रतरः जातः। हमास इत्यातङ्कवादी संघटन विरुद्धे जायमाने संघर्षे मृतकानां संख्या 1100मिता जाता। संयुक्त राष्ट्र सुरक्षा परिषद इत्यत्र जाते आपत्कालिके उपवेशने इस्राएल देशस्य राजदूतः हमास इत्यस्मिन् युद्धापराधस्य आरोपान् विहितवान्। भारत यात्रायै समागता तंजानिया देशस्य राष्ट्रपतिपदासीना सामिया सुलुहु हसनः अद्य कुर्यात् प्रधानमन्त्रिणा नरेन्द्र मोदिना समं द्विपक्षीयाः वार्ताः। राष्ट्रपतिभवने अपि विधास्यते तदीयं पारम्परिकं स्वागतम्। निर्वाचन आयोगः एनसीपी इत्यस्य दलस्य समूहद्वयीय कथनानि आश्रित्य अद्य प्रतिश्रावणाय सन्नद्धः। समूहद्वयेन एव स्वदलस्य नाम्नः निर्वाचनचिह्नस्य च निर्धारणं प्रबलतया घोष्यमाणमस्ति। रक्षामन्त्री राजनाथ सिंहः अद्य इटली फ्रांस देशयोः यात्रायै निर्गच्छेत्। यात्रायाः प्रथमे चरणे रक्षामन्त्री इटली देशस्य स्वीयसमकक्षेण सह विधास्यति मेलनं। ततः द्वितीये चरणे पेरिस् नगरे आयोजयिष्यमाणे पञ्चमे वार्षिके रक्षावार्ताक्रमे अपि असौ गृह्णीयात् प्रतिभागम्। क्रिकेट क्रीडायाः विश्वचषक प्रतियोगितायाम् अद्य न्यूजीलैंड दलं स्यात् नीदरलैंड्स् दलविरुद्धम्। ह्यः क्रीडितायां स्पर्धायां तावत् भारतेन विजयं प्राप्य कृतः। प्रतियोगितायां स्वकीयारम्भः। षट्स्तोभरक्षापुरस्सरं भारतीयेन दलेन ऑस्ट्रेलिया दलं पराजितम्। केएल राहुल विराट कोहली इत्येतयोः भद्रप्रदर्शनम्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। इस्राएल पैलेस्टाइन देशयोः जायमानः संघर्षः तीव्रतरः जातः अस्ति। हमास इत्यातङ्कवादी संघटन विरुद्धे जायमाने संघर्षे इस्राएल देशे मृतकानां संख्या 700मिता अथ आहतानां संख्या 2100तः अधिका जाता अस्ति। समग्रतः एतस्मिन् संघर्षे 1100संख्याकाः जनाः मृताः जाताः। तावत् केचन क्षेत्राणि अद्यापि हमास इत्यस्य आतङ्केभ्यः मुक्ताः न सन्ति। साम्प्रतमपि तत्र युद्धं प्रचलति इत्यस्मात् कारणात् मृतकानां संख्या वर्धेत इति अनुमीयते। हमास इत्यातङ्कवादी संघटनेन न्यूनातिन्यूनं 100संख्याकाः इस्राएल वास्तव्याः इदानीमपि बन्धकरूपेण गृहीताः इत्यपि अधिकारिणः पुष्टिं कृतवन्तः। तावत् इस्राएल देशस्य विभिन्नेषु नगरेषु क्षेपण्याक्रमणवशात् महती क्षतिः जाता अस्ति। अनेकेषु भवनेषु अग्निः प्रज्वलितः दरीदृश्यमानः तत्र। अथ एतेषाम् आक्रमणानां प्रतिक्रियारूपेण इस्राएल देशः गाजा क्षेत्रे प्रत्याक्रमणं कृतवान् अस्ति। इस्राएल सेनायाः प्रतीकारे 200तः अधिकाः जनाः मारितं गताः इति सूचना अवाप्यते। इस्राएल सैन्येन गाजा क्षेत्रस्य समीपे निवसन्तः जनाः गृहे एव तिष्ठन्तु इति आग्रहः कृतः। इस्राएल देशः स्वकीया आयरन डोम इत्येतेन सम्बद्धा विशेष रक्षा व्यवस्था इतोपि दृढतया सन्नद्धीकृता अस्ति। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यसौ तावत् उक्तवान् यत् हमास इत्येतत् भृशम् आक्रमणमूल्यं प्रत्यर्पयेत् इति। अथ तस्य किं भविष्यति इति अपि आतङ्किसङ्घटनेन कल्पना न कृता स्यात् इति। एतन्मध्ये बहवः देशाः इस्राएल देशाय स्वसमर्थनं ज्ञापितवन्तः सन्ति। विशेषतः संयुक्तराज्य अमेरिकादेशः तु युद्धोपकरणानां विशेषसहायतायै सर्वथा तत्परः इति सघोषं तत्पक्षतः प्रतिपादितम् अस्ति। इस्राएल देशे हमास इत्यस्य आतङ्क्याक्रमणम् आलक्ष्य विदेशराज्यमन्त्री वी मुरलीधरन् इत्यसौ उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी स्पष्टीकृतवान् यत् वयम् इस्राएल देशे जातात् आतङ्क्याक्रमणात् विस्मिताः अथ इस्राएल वास्तव्यैः सुदृढाः सन्तः सहैव स्मः इति। भारतीयदूतावासपक्षतः विनिर्धारिताः अपि तावत् विशेषनिर्देशाः अनुपाल्यमानाः सन्ति एव। Prime Minister has already very specifically mentioned that we are shocked at the terrorist attack on Israel and we stand in solidarity with the people of Israel. Instructions have been already given. The advisory has been issued by the Indian Embassy that Indians should be cautious. Indians should stay close to the places of their regular stay of thing.
and for any requirement, they should inform and be in touch with the Indian Embassy. केन्द्रीय राज्यमन्त्री पदासीना मीनाक्षी लेखी इत्यसौ उदघोषयत् यत् इस्रायेलदेशे बद्धान् भारतीयछात्रान् स्वदेशम् आनेतुं सर्वथा तत्परम् अस्ति भारतप्रशासनमिति। तया उक्तं यत् प्रधानमन्त्री अथ तदीयः कार्यालयः च वर्तमानाम् एकैकाम् अपि स्थितिं समीक्षेते अथ प्रभाविरीत्या छात्रान् ततः आनेतुम् अपेक्षितं सर्वं कुरुतः इति। The Prime Minister's office is directly supervising the situation and we are on the job. Even in the past, many students, including people from Andhra Pradesh, were stuck across. So whether it was Operation Ganga or Vande Bharat, we brought everyone back, and I'm sure Government of India and Prime Minister's office is directly in touch with those people and is working and monitoring the situation. भारतयात्रायां समागता तंजानियादेशस्य राष्ट्रपतिपदासीना सामिया सुलुहु हसनः अद्य प्रधानमन्त्रिणा नरेन्द्रमोदिना समं द्विपक्षीयाः वार्ताः कुर्यात्। सामिया सुलुहु हसनः स्वीयसमकक्षया राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया सममपि मेलनं करिष्यति। इतः पूर्वं परं राष्ट्रपतिभवने तंजानिया राष्ट्रपतेः पारम्परिकं स्वागतं समाचरिष्यते। द्वयोः देशयोः मध्ये अनेकानि सन्धिपत्राणि हस्ताक्षरिष्यन्ते। तंजानियादेशस्य राष्ट्रपतिः श्वः दिल्ल्याम् एकस्मिन् व्यापारनिवेशकार्यक्रमे अपि सम्मेलिष्यति। इतः पूर्वं सामिया सुलुहु हसनः विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण समं मेलनं कृतवती। नेतृद्वयमध्ये अनेकानि प्रकरणानि चर्चितानि। राष्ट्रपतेः पदनिभालनानन्तरं तंजानियादेशस्य राष्ट्रपतेः एषा प्रथमा भारतस्य यात्रा अस्ति। निर्वाचनायोगः राष्ट्रवादी कांग्रेस दलगतस्य पक्षद्वयस्य अधिकारम् अवलम्ब्य पुनः अद्य वादश्रवणं समाचरेत्। पक्षद्वयेन दलस्य नाम निर्वाचनचिह्नं च अधिकृत्य स्वीय अधिकारः सम्प्रस्तुतः अस्ति। इतः पूर्वं शुक्रवासरे निर्वाचनायोगेन शरद पवार अजित पवार इत्येतयोः पक्षाभ्यां पञ्जीकृतां याचिकाम् अवलम्ब्य वादश्रवणं समाचरितमासीत्, यत्र अजित पवार पक्षेण 42 विधायकानां समर्थनस्य अधिकारः प्रस्तुतः आसीत्। ध्येयास्पदमस्ति यत् एषः विवादः तदा आरब्धः यदा अजित पवार इत्यसौ महाराष्ट्रे एनडीए प्रशासने सम्मिलितवान् अथ राष्ट्रवादी कांग्रेस दले च स्वीय अधिकारं प्रस्तुतवान्। तावत् अजित पवार इत्येतस्य एतं पदक्रमं विरुध्य शरद पवार इत्यसौ निर्वाचनायोगं प्रति गतः। रक्षामन्त्री राजनाथ सिंह अद्य प्रभृति अक्टोबर मासस्य 12 दिनाङ्कं यावत् इटली फ्रांस देशयोः यात्रायां स्यात्। निजदेशद्वयस्य यात्रायाः प्रथमे चरणे रक्षामन्त्री रोमनगरे इटली देशस्य रक्षामन्त्रिणा गुइडो क्रिसेटो इत्येतेन समं सम्मेलनं समाचरिष्यति। अवधेयास्पदमस्ति यत् ऐषमः मार्च मासे इटली देशस्य प्रधानमन्त्रिणः भारतयात्रावधौ भारते इटली देशयोः मध्यगताः सम्बन्धाः रणनीतिकसहभागिता सन्दर्भं यावत् अग्रे प्रापिताः। तावत् यात्रायाः द्वितीये अन्तिमे च चरणे राजनाथ सिंहः पेरिस नगरे स्वीय समकक्षेण फ्रांस सशस्त्रबलमन्त्रिणा सेबेस्टियन लेकोर्नु इत्येतेन समं पञ्चम्यां वार्षिकरक्षावार्तायां सहभागितां समाचरिष्यति। देशद्वयस्य मध्ये महत्त्वपूर्णौद्योगिकसहयोगसहिताः सशक्तव्यापकद्विपक्षीयाः रक्षासम्बन्धाः सन्ति। युगपदेव रक्षामन्त्री रोम पेरिस नगरयोः औद्योगिकसहयोगपरकेषु सम्भावितावसरेषु चर्चार्थं रक्षोद्योगस्य कार्यकारी प्रमुखैः अथ वरिष्ठैः प्रतिनिधिभिः सममपि संवादं साधयिष्यति। अधुना अल्पविरामस्य कालः, पुनः मिलामः एतस्य अल्पविरामस्य अनन्तरम्। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। पुनरपि स्वागतं समेषां वार्ता प्रसारणे एतस्मिन्। उत्तराखण्डस्य नैनीताल जनपदे गतदिने 32 जनैः भरितम् एकं बसयानं खात्यां पतित्वा दुर्घटनाग्रस्तं सञ्जातम्। एतस्यां दुर्घटनायां 3 जनाः मृताः, अनेके च व्रणिताः।
चिकित्सालयं प्रति अपि ते व्रणिताः सम्प्रापिताः सन्ति। स्थानीय अधिकारी सूचितवान् यत् दुर्घटनास्थले साहाय्योद्धारकार्येषु 28 जनाः परित्राताः। ये नैनीताल के मंगोली क्षेत्र में एक बस के गिरने की सूचना मिली और इसकी सूचना के बाद में जो हमारी रेस्क्यू टीम है, SDRF की लोकल टीम जो हो गई, थाने की टीम हो गई, पुलिस की टीम यहाँ मौके पर आई और रेस्क्यू ऑपरेशन शुरू किया गया है। इसमें अब तक जो है 28 लोगों को हमने रेस्क्यू किया है और 3 लोग जो हैं उनकी डेथ हो चुकी है, उनकी बॉडी भी हमने निकाल ली है। बाकी 1-2 लोग और बचे हैं, उनकी भी रेस्क्यू किया जा रहा है। तत्र शिकागो नगरे सहस्राधिकसंख्यायां प्रदर्शनकारिणः पैलेस्टाइन देशस्य समर्थने प्रदर्शनं कृतवन्तः। अथ संयुक्तराज्यामेरिकीयं प्रशासनं समाहूतवन्तः यत् इस्रायेलदेशाय संयुक्तराज्यामेरिकीयप्रशासनं न कथमपि सहयोगं कुर्यात् इति। अफगानिस्ताने भूकम्पाघातेन सहस्राधिकपरिवाराः भृशं दुष्प्रभाविताः जाताः। प्रायः 25,000 च मृताः। तावत् लक्षशः जनाः अनया विभीषिकया पीडिताः सन्ति। भूकम्पस्य अनन्तरं तत्र अफगानिस्तानस्य शासकेन तालिबान् इत्येतेन सहायतार्थम् अन्यदेशाः निवेदिताः सन्ति। साम्प्रतमपि निरुद्धानां शवानां निष्कासनार्थं सजवं कार्यं प्रवर्तमानमस्ति। उल्लेखनीयम् एतत् यत् अफगानिस्तानस्य हिन्दुकुशपर्वतशृङ्खला स्थितं विशालं क्षेत्रं भूकम्पसम्भावितम् अस्ति, यत्र यदा कदा भूकम्पाघातः अनुभूयते एव। क्रिकेट क्रीडायाः विश्वचषकप्रतियोगितायाः एकदिवसीये द्वन्द्वे अद्य न्यूजीलैण्ड-दलं नीदरलैण्ड्स्-दलविरुद्धं स्यात्। हैदराबादे आयोजयिष्यमाणे एतस्मिन् द्वन्द्वे न्यूजीलैण्ड-दलं द्वितीयवारं विजयार्थं प्रयतेत। ध्येयास्पदमस्ति यत् विश्वचषकस्पर्धायाः आरम्भिके द्वन्द्वे किवी इति दलेन इंग्लैण्ड-दलं महत् अङ्कान्तरालेन पराभूतमासीत्। अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषकप्रतियोगितायाः स्वकीया आद्या स्पर्धा भारतेन ऑस्ट्रेलियादलविरुद्धं क्रीडता विजिता। निर्धारितानां 200 धावनाङ्कानां लक्ष्यं भारतेन षट्स्तोभरक्षापुरस्सरं समर्जितं। प्रथमं क्रीडता ऑस्ट्रेलियादलेन 99,100 धावनाङ्काः एव उपार्जिताः आसन्। लक्ष्यस्य अनुसरणं कुर्वन् विराट कोहली 85 धावनाङ्कान् अथ KL राहुल इत्यसौ 97 धावनाङ्कान् समर्जयत्। एवं भारतेन ऐषमः विश्वचषकप्रतियोगितायाः आरम्भः विजयेन विहितः। एशिया खेलसु पदकार्जनानन्तरं स्वदेशं समागतानां क्रीडकानाम् अन्ताराष्ट्रीये विमानपत्तने भव्यं स्वागतं समाचरितम्। ध्येयास्पदमस्ति यत् हाङ्गझू नगरे आयोजितासु एशिया क्रीडासु भारतेन स्वीयम् अद्भुतं प्रदर्शनं समाचरितम्। अत्र येऽपि क्रीडकाः सन्ति ते अत्र पुनरपि आगताः सन्ति भारतदेशं। तेषां स्वागतं जायमानमस्ति इति वयम् अत्र पश्यन्तः स्मः। सर्वे उत्साहिनः भूत्वा दर्शकाः अपि उत्साहिनः सन्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।